गोष्ठ्याय च नमः कल्प्याय च गेह्याय च नमो हृदयाय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोरव्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इगुकृभ्यो धनुष्कृभ्यश्च वो नमो नमो वाकीकेभ्यो देवानां हृदयेभ्यो नमो विचिन्वतेभ्यो नमो विच्छिन्नद्गेभ्यो नम आनिर्हयेभ्यः त्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेकां पशूनां मा।